नमस्ते पादुके पुंसां समसान्वसेदभे यदा रोगस्य वेदांता वन्ति वैदालिका स्वयम् उजितम् उबर्निसरिष्यन् रङ्गनादप्रभादे विधिशिवसनकाद्यान् बाह्यगच्छा निरुद्धान् चरणकमलसेवासौघ्यसाम्राज्यभाजां प्रथमविहितभाकां पादुकामात्रियेदः पद्माजुष्ं भजति चरणं पादुका लब्धवारा प्रत्या सन्ध्यास्तव परिजना प्रादरास्तानयोग्याः अर्धोन्मेषान् अधिकशुभकाम् अर्धनिद्रानुशङ्कां नाभिपत्ने तव नयनयो नादपश्यन्ति शोभाम् उपनपदिमुहूर्तं शेषसिद्धान्तसिद्धं दधिकचरणरक्षा रङ्गनाथत्वेषा मृदुपदं मदिरूवा मञ्चुभि सिञ्चितै स्वे उपदिशत् जनानाम् उत्सरारम्भवादां गङ्गाधीशमरुद्वणयस्य मुकुडान् आम्नाय वृन्दस्य वा प्रियानीय समर्पित विधिमुखे वारक्रममाता कदये वाहारोहणसुभृदं श्रमवरं सम्यक् विधेनुं क्षमा लीलासञ्चरणप्रिया सप्रजुते भुजं पादुका वृद्धं क्रमेण बहुधा नियतं विधीनाम् अत्तं द्दीयम् इदमङ्कुरिदं दवाग्नः नीलासगिभि उपनीयनिवेश्यमाना मङ्क्तं प्रभो द्रवयदे मणिपादुः त्वां दिव्या भ्रसोभि उपदर्चितदीपवर्गे रङ्गाधिराजसुभगे रचनीमुगेऽस्मिन् संरक्षणी चरणयो सविधा वृत्तिः नीराजनाशनम् असौ न स्वयं त्वाम् आसनादुचितम् आसनाद्रं रङ्गनाद यदि गन्तुं हि हसे सन्दनेन विधिना समर्पितां सप्रसादम् अधिरोहपादुघां परिजनमविराभि प्रेषित प्राञ्जलिस्त्वां प्रणमदिमदनोऽयं देव सिद्धान्तदासः पणिपदसयनीयं प्रापयित्रीसलीलं पदकमलम् इयं ते पादुका पर्युपास्ताम् ಇಗಮ ವಂದಿ ವಸಸ ಸಮೇ ಸಮೇ ಗೃಹೀತ ಸಂಕೇತ ಅಭಿಚರ ಚರಣರಂಗನಾದುಕೆ ಇ ಪಾದು ವೈದ್ಯಾಳಿ ಪವಮೀ ಸೌರೆ ಶೃಂಗಾರ ಜ್ಯೇಷ್ಠಾಂ ಪ್ರಸೂತಿಂ ಪಾದುಕಾಂಭೆ ಯಾಂ ಎಷ್ಟ ಪುಂಕ್ ಸುದ್ಧಾಂಥ ಪೂರ್ವ ಪಕ್ಷದಿ ಪ್ರಭು प्रणदत्तसेन्द्रमौलिमाला मघरन्दात्तपराहपङ्किलेन अनुलिम्बदिपादुके स्वयं त्वाम् अनुरूपेण पदेन रङ्गनादः अवदादहि मां सुखानुशक्तं पदरक्षे त्वयि रङ्गिन कदाचित् किमपि स्थितम् अद्वितीयमाल्यं विलह्यावस्थितमौक्तिकं स्मरामि अगसाय गृहीतरङ्गनादाम् अवरोधाङ्गणगणसेम्निपादुघेत्वां सुतृज स्वयम् अर्चयन्ति दूर अवधं सोद्बलवासितैभाङ्गैः निर्निर्भिच्छमानम् अभिनूतनसन्निवेशं कैवल्यकल्पितविभूषणकाय कान्तिं कालेषु निर्विशे रङ्गयुवानं एका श्रृङ्गारनितरसिकं मणिपादरक्षे निद्रायिस्तस्य कमिदो मणिपादुघेत्वम् पैर्यङ्किका परिसरं प्रति पद्यमान श्वासा निलपृशलितेन भजस्य भीष्णं नाभिसरोजरज नवं रङ्गरागं सयिदवधिराज्यं वाद्गे रङ्गबन्धो चरणकमलस्वास्वे साधनं वत्तसे त्वं पणिपतिशयनीहा उत्थिदस्य प्रभाते प्रथमनयनबादं भावदं प्रोक्तुकामा चरणकमलसङ्गारङ्गनाथस्य नित्यं निगमपरिमलं तं पादुके निर्वमन्ति नियतिम् अधिशयानावत् शेषावरोधं हृदयम् अधिवसन्तीं मालिकां वैजह्यन्तीं उपनिषदबलाभिनित्यमुत्तं चनीयं किमपि चलति कन्याहस्तः सम्भावनार्घं तव चरणरक्षे देवी लीलारविन्दम् शरणसरसिजं तत्सारचानूरहन्तुः अखिलान्तपुरवारेषु अनेकवारं पदावनेश्वरम् अनुभवति रङ्गनादा विहारविक्रान्ते सहसरीं भवतीं यदि पादुकासहसे शृङ्कारपत्तदि दशमे